श्री आदिनाथ भगवान की जय। आचार्य गुरुवर श्री विद्यासागर जी महाराज की जय। स्वयं भुवे नमस्तुभ्य मुत्पाद्यात्मानमात्मनि स्वात्मनैव तथोद्भूत वृत्ते चिन्त्यवृत्ते नमस्ते जगतांपत्ये लक्ष्मी भर्त्रे नमोस्तुते विदांवर नमस्तुभ्यं नमस्ते वदतांवर कामशत्रुहणं देव मामनन्ति मनीषिणः त्वामानमन् सुरेण्मौली भामालाभ्यर्चितक्रमं ध्यानत्रुघण निर्भिन्न घनघाती महातरुः अनंत भव संतान जयादासीदनन्तचित् त्रैलोक्य निर्जया वाप्त दुर्दर्पमति दुर्जयम् मृत्युराजं विजित्यासित् जिनमृत्युञ्जयो भवान् विधूताशेष संसार बंधनो भव्य बांधवः त्रिपुरारिस्त्वमेवासी जन्म मृत्यु चरांतिकृत त्रिकाल विषयाशेष तत्वभेदात्रिधोत्थितं केवलाख्यं दधत् चक्षुः त्रिनेत्रोऽसि त्वमीशितः त्वामन्धकान्तकं प्राहुर्मोहान्धासुरमर्दनात् अर्धन्ते नारयो यस्मा दर्धनारीश्वरोऽस्यतः शिवः शिवपदाध्यासात् दुरितारी हरोहरः शंकरः कृतशल्लोके शंभवंस्त्वं भवंसुखे वृषभोऽसि जगज्येष्ठः पुरुःपुरगुणोदयै नाभेयो नाभिसंभूते ऋक्ष्वाकुकुलनन्दनः त्वमेकः पुरुषस्कन्धस्त्वं ते लोकस्य लोचने त्वं त्रिधा बुद्धसन्मार्गस्त्रिक्यस्त्रिक्यानधारकः चतुः शरणमाङ्गल्य मूर्तिस्त्वं चतुरस्रधिः पञ्चब्रह्मवयो देव पावनस्त्वं पुनीहि मां स्वर्गावतारिणे तुभ्यं सत्यो जातात्मने नमः जन्माभिषेकवामाय वामदेव नमोस्तुते सन्निष्क्रान्तावघोराय पदं परममीयुषे केवलज्ञानसंसिद्धा वीशानाय नमोस्तुते पुरस्तत्पुरुषत्वेन विमुक्तपदभाजिने नमस्तत्पुरुषावस्थां भाविनीं तेत्य विभ्रते ज्ञानावरणनिर्हासान् नमस्ते नन्तचक्षुषे दर्शनावरणोच्छेदान् नमस्ते विश्वदृश्वने नमो दर्शनमोहग्ने क्षायिकामलदृष्टये नमश्चारित्रमोहग्ने विरागाय महोजसे नमस्ते नन्तवीर्याय नमो नन्त सुखात्मने नमस्ते नन्तलोकाय लोकालोकविलोकिने नमस्ते नन्तदानाय नमस्ते नन्तलब्धये नमस्ते नन्तभोगाय नमो नन्तोपभोगिने नमः परमयोगाय नमस्तुभ्यमयोनये नमः परमपूताय नमस्ते परमर्षये नमः परमविद्याय नमः परमतच्छिरे नमः परमतत्त्वाय नमस्ते परमात्मने नमः परमरूपाय नमः परमतेजसे नमः परममार्गाय नमस्ते परमेष्ठिने परमार्थिजुषे धाम्ने परमज्योतिषे नमः नमः पारे तमः प्राप्त धाम्ने परतरात्मने नमः क्षीणकलङ्काय क्षीणबन्ध नमोस्तुते नमस्ते क्षीणमोहाय
क्षीण दोषाय ते नमः नमः सुगतये तोभ्यं शोभनां गतिमीयुषे नमस्ते तिन्द्रियज्ञान सुखायानिन्द्रियात्मने कायबंधन निर्मोक्षा दकायाय नमोस्तुते नमस्तुभ्यमयोगाय योगिनामधियोगिने अवेदाय नमस्तुभ्य मकशायाय ते नमः नमः परमयोगीन्द्र वन्दितांघ्रिद्वयाय ते नमः परमविज्ञान नमः परमसंयम नमः परमदृक्दृष्ट परमार्थाय ते नमः नमस्तुभ्यमलेश्याय शुक्लेश्यांशकस्पृशे नमो भव्येतरावस्था व्यतीताय विमोक्षिणे संज्ञसंज्ञी द्वयावस्था व्यतिरिक्तामलात्मने नमस्ते वीतसंज्ञाय नमः क्षायिकदृष्टये अनाहाराय तृप्ताय नमः परमभाजुषे व्यतीताशेषदोषाय भवाब्धे पारमीयुषे अजराय नमस्तुभ्यं नमस्ते वीतजन्मने अमृत्यवे नमस्तुभ्य मचलायाक्षरात्मने अलमास्तांगुणस्तोत्र मनन्तास्तावका गुणः त्वान्नाम स्मृति मात्रेण पर्युपासीषामहे एवं स्तुत्वा जिनं देवं भक्त्या परमया सुधीः पठेतष्टोत्तरं नाम्नां सहस्रं पापशान्ते इति प्रस्तावना प्रसिद्धाष्टसहस्रेद्ध लक्षणं त्वांगिरां पतिं नाम्नामष्टसहस्रेण तोष्टुमोभीष्टसिद्धये श्रीमान् स्वयंभुर्वृषभः शंभवः शंभुरात्मभुः स्वयं प्रभः प्रभुर्भोक्ता विश्वभूरपुनर्भवः विश्वात्मा विश्वलोकेशो विश्वतश्चक्षुरक्षरः विश्ववित् विश्ववित्येषु विश्वयोनिरनश्वरः विश्वदृष्ट्वा विभुर्धाता विश्वेशो विश्वलोचनः विश्वव्यापी विधिर्वेदः शाश्वतो विश्वतो मुखः विश्वकर्मा जगच्चेष्ठो विश्वमूर्तिर्जिनेश्वरः विश्वदृक्विश्वभूतेषु विश्वज्योतिरनीश्वरः जिनो जिष्णुरमेयात्मा विश्वरीशो जगत्पतिः अनन्तजीतचिन्त्यात्मा भव्यबन्धुरबन्धनः युगादिपुरुषो ब्रह्मा पञ्चब्रह्ममयः शिवः परः परतरः सूक्ष्मः परमेष्ठी सनातनः स्वयं ज्योतिरजो जन्मा ब्रह्मयोनिरयोनिजः मोहारिविजयी जेता धर्मचक्री दयाध्वजः प्रशान्तारिरनन्तात्मा योगी योगीश्वरार्चितः ब्रह्मविद् ब्रह्मतत्त्वज्ञो ब्रह्मोद्या विद्यतीश्वरः शुद्धो बुद्धः प्रबुद्धात्मा सिद्धार्थः सिद्धशासनः सिद्ध सिद्धान्तविध्येयः सिद्धसाध्यो जगद्धितः सहिष्णुरच्युतोऽनन्तः प्रभविष्णुर्भवोद्भवः प्रभुष्णुरजरोचर्यो भ्राजिष्णुरधीश्वरो व्ययः विभावसोरसम्भूष्णुः स्वयं भूष्णुः पुरातनः परमात्मा परं ज्योतिस्त्रिजगत्परमेश्वरः इति श्रीमदादिशतं नामधारी जिनेन्द्रेभ्यो नमो नमः दिव्यभाषापतिर्दिव्यः पूतवाक्पूतशासनः भूतात्मा परमज्योतिर्
धर्माध्यक्षोदमीश्वर श्रीपतिर्भगवान्नरहन् नरचा विरचा शुचिः तीर्थकृत् केवलीशानः पूजार्हः स्नातकोमलः अनन्तदीप्तिर्ज्ञानात्मा स्वयं बुद्धः प्रजापतिः मुक्तः शक्तो निराबाधो निष्कलो भुवनेश्वरः निरञ्जनो जगज्योतिर्निरुक्तोक्तिर्निरामयः अचलस्थितिरक्षोभ्यः कूटस्थः स्थाणुरक्षयः अग्रणिर्ग्रामणिर्नेता प्रणेता न्यायशास्त्रकृत् शास्ताधर्मपतिर्धर्म्यो धर्मात्मा धर्मतीर्थकृत् वृषध्वजो वृषाधीशो वृषकेतुर्वृषायुधः वृषो वृषपतिर्भर्ता वृषभाङ्को वृषोद्भवः हिरण्यनाभिर्भूतात्मा भूतभृद्भूतभावनः प्रभवो विभवो भास्वान् भवो भावो भवान्तकः हिरण्यगर्भः श्रीगर्भः प्रभूतविभवोद्भवः स्वयं प्रभुः प्रभूतात्मा भूतनाथो जगत्प्रभुः सर्वादिः सर्वदृक्सार्वः सर्वज्ञः सर्वदर्शनः सर्वात्मा सर्वलोकेशः सर्ववित् सर्वलोकजित् सुगतिः सुश्रुतः सुश्रुत् सुवाक् सूरिर्बहुश्रुतः विश्रुतो विश्वतः पादो विश्वशीर्षः शुचिश्रवः सहस्रशीर्षः क्षेत्रज्ञः सहस्राक्षः सहस्रपाद् भूतभव्यभवद्भर्ता विश्वविद्यामहेश्वरः इति श्रीदिव्यादिशतम नामधारी जिनेन्द्रेभ्यो नमो नमः। स्थविष्ठः स्थविरो ज्येष्ठः पृष्ठः पृष्ठो वरिष्ठधीः स्थेष्ठो गरिष्ठो बंहिष्ठः श्रेष्ठो निष्ठो गरिष्ठगिः विश्वभृद् विश्वसृट् विश्वेत् विश्वभुग् विश्वनायकः विश्वाशिर्विश्वरूपात्मा विश्वजित् विजितान्तकः विभवो विभयो वीरो विशोको विचरोचरन् विरागो विरतो संगो विविक्तो वीतमत्सरः विनेय जनता बन्धुर्विलीनाशेषकल्मषः वियोगो योग विद्विद्वान् विधाता सुविधिः सुधिः शान्तिभाक् पृथिवीमूर्तिः शान्तिभाक् सलिलात्मकः वायुमूर्तिरसङ्गात्मा वहनी मूर्तिरधर्मधृक् सुयज्वा यजमानात्मा सुत्वा सूत्रामपूजितः ऋत्विक् यज्ञपतिर्यज्ञो यज्ञाङ्गममृतं हविः व्योममूर्तिरमूर्तात्मा निर्लेपो निर्मलोचलः सोममूर्तिः सुसौम्यात्मा सूर्यमूर्तिर्महाप्रभः मन्त्रविन्मन्त्रकृन्मन्त्री मन्त्रमूर्तिरनन्तकः स्वतन्त्रस्तन्त्रकृत्स्वान्तः कृतान्तान्तः कृतान्तकृत् कृतीकृतार्थः सत्कृत्यः कृतकृत्यः कृतक्रतुः नित्यो मृत्युञ्जयो मृत्युरमृतात्मामृतोद्भवः ब्रह्मनिष्ठः परं ब्रह्म ब्रह्मात्मा ब्रह्मसम्भवः महाब्रह्मपतिर्ब्रह्मेण महाब्रह्म परेश्वरः सुप्रसन्नः प्रसन्नात्मा ज्ञानधर्मदमप्रभुः प्रशमात्मा प्रशान्तात्मा पुराणपुरुषोत्तमः इति स्थविष्ठादिशतम नामधारी जिनेन्द्रेभ्यो नमो नमः। महाशोकध्वजो शोकः कः स्रष्टा पद्मवेष्टरः पद्मेशः पद्मसम्भूतिः पद्मनाभिरनुत्तरः पद्मयोनिर्जगद्योनि रित्यः स्तुत्यः स्तुतीश्वरः स्तवनार्हो ऋषिकेशो
जित जेयः कृतक क्रियः गणाधिपो गणज्येष्ठो गण्यः पुण्यो गणाग्रणी गुणाकरो गुणाम्भोधिर् गुणज्ञो गुणनायकः गुणादरी गुणोच्छेदी निर्गुणः पुण्यगीर्गुणः शरण्यः पुण्यवाक्पूतो वरेण्यः पुण्यनायकः अगण्यः पुण्यधीर्गुण्यः पुण्यकृत् पुण्यशासनः धर्माय रामो गुणग्रामः पुण्यापुण्यनिरोधकः पापापेतो विपापात्मा विपाप्मा वीतकल्मषः निर्द्वन्द्वो निर्मदः शान्तो निर्मोहो निरुपद्रवः निर्निमेषो निराहारो निष्क्रियो निरुपप्लवः निष्कलङ्को निरस्तैना निर्धूतागा निराश्रवः विशालो विपुलज्योति रतुलो चिन्त्य वैभवः सुसंवृतः सुगुप्तात्मा सुहृत्सुनयतत्त्ववित् एकवीद्यो महावीद्यो मुनिः परिवृढः पतिः धीशो वीद्यानिधिः साक्षी विनेता विहतान्तकः पिता पितामहः पाता पवित्रः पावनो गतिः राताभिषग्वरो वर्यो वरदः परमः पुमान् कविः पुराणपुरुषो वर्षीयान् वृषभः पुरुः प्रतिष्ठा प्रसवो हेतुर्भुवनैकपितामहः इति श्रीमहाशोकध्वजादिशतम् नामधारी जिनेन्द्रेभ्यो नमो नमः श्रीवृक्षलक्षणः लक्ष्णो लक्षण्यः शुभलक्षणः निरक्षः पुण्डरीकाक्षः पुष्कलः पुष्करेक्षणः सिद्धिदः सिद्धसङ्कल्पः सिद्धात्मा सिद्धसाधनः बुद्धबोध्यो महाबोधिर्वर्धमानो महर्धिकः वेदांगो वेदविद्वेद्यो जातरूपो विदाम्बरः वेदवेद्यः स्वसंवेद्यो विवेदो वदताम्बरः अनादिनिधनो व्यक्तो व्यक्तवाक्व्यक्तशासनः युगादिकृत्युगाधारो युगादिर्जगदादिजः अतीन्द्रोऽतीन्द्रियोऽधीन्द्रो महेन्द्रोऽतीन्द्रियार्थदृक् अनिन्द्रियोऽहमिन्द्रार्च्यो महेन्द्र महितो महान् उद्भवः कारणं कर्ता पारिगो भवतारकः अगायो गहनं गुह्यं परार्घ्यः परमेश्वरः अनन्तर्धीरमेयर्धि प्रचिन्त्यर्धिः समग्रधिः प्राग्र्यः प्राग्रहरोऽभ्यग्रह प्रत्यग्रोग्र्योऽग्रिमोऽग्रजः महातपा महातेजा महोदर्को महोदयः महायशा महाधामा महासत्त्वो महाधृतिः महाधैर्यो महावीर्यो महासम्पन्महाबलः महाशक्तिर्महाज्योतिर्महाभूतिर्महाद्युतिः महामतिर्महानीतिर्महाक्षान्तिर्महादमः महाप्राज्ञो महाभागो महानन्दो महाकविः महामहामहाकीर्तिर्महाकान्तिर्महावपुः महादानो महाज्ञानो महायोगो महागुणः महामहपतिः प्राप्त महाकल्याणपञ्चकः महाप्रभुर्महाप्राति हार्याधीशो महेश्वरः इति श्रीवृक्षादिशतं नामधारी जिनेन्द्रेभ्यो नमो नमः महामुनिर्महामौनी महाध्यानी महादमः महाक्षमो महाशीलो महायज्ञो महामखः महाव्रतपतिर्महियो महाकान्तिधरोऽधिपः महामैत्री महामेयो महोपायो महोमयः
महाकारुणिको मन्ता महामन्त्रो महायतिः महानादो महाघोषो महेज्यो महसाम्पतिः महाधरधरो धुर्यो महोदार्यो महिष्ठवाक् महात्मा महसान्धाम महर्षिर्महितोदयः महाक्लेशाङ्कुशः शूरो महाभूतपतिर्गुरुः महापराक्रमो नन्तो महाक्रोधरिपुर्वशी महाभवाभिसंतारिर्महामोहाद्रिसूदनः महागुणाकरः क्षान्तो महायोगीश्वरः शमी महाध्यानपतिर्ध्याता महाधर्मा महाव्रतः महाकर्मारिहात्मज्ञो महादेवो महेशिताम् सर्वक्लेशापहः साधुः सर्वदोषहरो हरः असङ्ख्येयो प्रमेयात्मा शमात्मा प्रशमाकरः सर्वयोगीश्वरो चिन्त्यः श्रुतात्मा विष्टरश्रवः दान्तात्मा दमतीर्थेषु योगात्मा ज्ञानसर्वगः प्रधानमात्मा प्रकृतिः परमः परमोदयः प्रक्षीणबन्धः कामारिः क्षेमकृत् क्षेमशासनः प्रणवः प्रणयः प्राणः प्राणदः प्रणतेश्वरः प्रमाणं प्रणिधिर्दक्षो दक्षिणोद्धर्युरध्वरः आनन्दो नन्दनो नन्दो वन्द्यो निन्द्योऽभिनन्दनः कामः कामदः काम्यः कामधेनुररिञ्जयः इति श्रीमहामुन्यादिशतं नामधारी जिनेन्द्रेभ्यो नमो नमः। असंस्कृतसुसंस्कारः प्राकृतो वैकृतान्तकृत् अन्तकृत्कान्तगुहकान्तश्चिन्तामणिरभीष्टदः अचितोचितकामारी रमितोमितशासनः चितक्रोधो चितामित्रो जितक्लेशो चितान्तकः जिनेन्द्रः परमानन्दो मुनीन्द्रो दुन्दुभिस्वनः महेन्द्रवन्द्यो योगीन्द्रो यतीन्द्रो नाभिनन्दनः नाभेयो नाभिजो जातः सुव्रतो मनुरुत्तमः अभेद्योन्नत्ययो नाश्वा नधिकोऽधिगुरुः सुगिः सुमेधाविक्रमी स्वामी दुराधर्षो निरुत्सुकः विशिष्टः शिष्टभुक्षिष्टः प्रत्ययः कामनो नघः क्षेमी क्षेमङ्करो क्षय्यः क्षेमधर्मपतिः क्षमिः अग्राह्यो ज्ञाननिग्राह्यो ध्यानगम्यो निरुत्तरः सुकृती धातुरित्यार्हः सुनयश्चतुराननः श्रीनिवासश्चतुर्वक्त्रश्चतुरास्यश्चतुर्मुखः सत्यात्मा सत्यविज्ञानः सत्यवाक् सत्यशासनः सत्याशिः सत्यसन्धानः सत्यः सत्यपरायणः स्थीयान्स्थवीयान्नेदीयान्दवीयान् दूरदर्शनः अणोरणीयानणोर्गुरुरात्योगरीयसां सदा योगः सदा भोगः सदा तृप्तः सदा शिवः सदा गतिः सदा सौख्यः सदा विद्यः सदोदयः सुघोषः सुमुखः सौम्यः सुखदः सुहितः सुहृत् सुगुप्तो गुप्तिभृद्गुप्ता लोकाध्यक्षोऽधमीश्वरः इति श्री असंस्कृतादिशतम नामधारी जिनेन्द्रेभ्यो नमो नमः। ब्रहन् बृहस्पतिर्वाग्मी वाचस्पतिरुदारधिः मनीषी धीषणो धीमान् क्षेमो शीशो गिराम्पतिः नैकरूपो नयोत्तुङ्गो नैकात्मा नैकधर्मकृत् अविज्ञेयो प्रतर्क्यात्मा कृतज्ञः कृतलक्षणः ज्ञानगर्भो दयागर्भो रत्नगर्भः प्रभास्वरः पद्मगर्भो जगद्गर्भो
हेमगर्भः सुदर्शनः लक्ष्मीवास्तितशाध्यक्षो दृढीयानि नैषितां मनोहारो मनोज्ञाङ्गो धीरो गम्भीरशासनः धर्मयूपो दयायागो धर्मनेमिर्मुनीश्वरः धर्मचक्रायुधो देवः कर्महा धर्मघोषणः अमोघवागमोघाग्यो निर्मलो मोघशासनः स्वरूपः सुभगस्त्यागी समयज्ञः समाहितः सुस्थितः स्वास्थ्यभाक्स्वस्थो नीरजस्को निरुद्धवः अलेपो निष्कलङ्कात्मा वीतरागो गतस्प्रहः वशीन्द्रियो विमुक्तात्मा निःसपत्नो जितेन्द्रियः प्रशान्तोऽनन्तधामर्षिर्मङ्गलं मलहानघः अनीद्रगुपमा भूतो दिष्टिर्दैवमगोचरः अमूर्तो मूर्तिमानेको नैको नानैकतत्त्वदृक् अध्यात्मगम्यो गम्यात्मा योगविद्योगिवन्दितः सर्वत्र गः सदाभावी त्रिकालविषयार्थदृक् शङ्करः संवदोदान्तो दमीक्षान्तिपरायणः अधिपः परमानन्द परात्मज्ञः परात्परः त्रिजगद्वल्लभोऽभ्यर्चस् त्रिजगन्मङ्गलोदयः त्रिजगत्पतिपूज्याङ्घ्रिस् त्रिलोकाग्रशिखामणिः इति श्रीबृहदादिशतं नामधारी जिनेन्द्रेभ्यो नमो नमः। त्रिकालदर्शी लोकेशो लोकधाता दृढप्रतः सर्वलोकातिगः पूज्यः सर्वलोकैकसारथिः पुराणः पुरुषः पूर्वः कृतपूर्वाङ्गविस्तरः आदिदेवः पुराणाद्यः पुरुदेवोऽधिदेवता युगमुख्यो युगज्येष्ठो युगादिस्थितिदेशकः कल्याणवर्णः कल्याणः कल्यः कल्याणलक्षणः कल्याणप्रकृतिर्दीप्त कल्याणात्मा विकल्मषः विकलङ्कः कलातीतः कलिलग्नः कलाधरः देवदेवो जगन्नाथो जगद्बन्धुर्जगद्विभुः जगद्धितैषी लोकज्ञः सर्वगो जगदक्रजः चराचरगुरुर्गोप्यो गूढात्मा गूढगोचरः सद्यो जातः प्रकाशात्मा ज्वलज्ज्वलनसप्रभः आदित्यवर्णो भरमाभः सुप्रभः कनकप्रभः सुवर्णवर्णो रूक्माभः सूर्यकोटिसमप्रभः तपनीयनिभस्तुङ्गो बालार्काभो नलप्रभः सन्ध्याभ्रबभ्रूर्हेमाभस्तप्तचामीकरच्छविः निष्टप्तकनकच्छायः कनककाञ्चनसन्निभः हिरण्यवर्णः स्वर्णाभः शातकुम्भनिभप्रभः द्युम्नाभोजातरूपाभस्तप्तजाम्बूनदद्युतिः सुधौतकलधौतश्रीः प्रदीप्तो हाटकद्युतिः शिष्टेष्टः पुष्टिदः पुष्टः स्पष्टः स्पष्टाक्षरः क्षमः शत्रुघ्नो प्रतिघोमोघः प्रशास्ता शासिता स्वभुः शान्तिनिष्ठो मुनिज्येष्ठः शिवतातिः शिवप्रदः शान्तिदः शान्तिकृच्छान्तिः कान्तिमान् कामितप्रदः श्रेयो निधिरधिष्ठानमप्रतिष्ठः प्रतिष्ठितः सुस्थिरः स्थावरः स्थाणुः प्रथीयान् प्रथितः प्रथुः इति श्रीत्रिकालदर्श्यादिशतं नामधारी जिनेन्द्रेभ्यो नमो नमः। दिग्वासावातरशनो निर्ग्रन्थेशो निरम्बरः निष्किञ्चनो निराशंसो ज्ञानचक्षुरमुमुहः
तेजो राशिरनन्तौजा ज्ञानाभिशील सागरः तेजोमयो मितज्योतिर् ज्योतिर्मूर्तिस्तमोपः जगच्चूडामणिर्दीप्तः संवान् विघ्नविनायकः कलिघ्नः कर्मशत्रुघ्नो लोकालोकप्रकाशकः अनिद्रालूरतन्द्रालुर्जागरूकः प्रमामयः लक्ष्मीपतिर्जगज्ज्योतिर्धर्मराजः प्रजाहितः मुमुक्षुर्बन्धमोक्षज्ञो जिताक्षोचितमन्मथः प्रशान्तरसशैलूषो भव्यपेटकनायकः मूलकर्ताखिलज्ज्योतिर्मलघ्नो मूलकारणः आप्तो वागीश्वरः श्रेयाश्रायसोक्तिर्निरुक्तवाग् प्रवक्ता वचसामीशो मारचित्विषभाववित् सुतनुस्तनुनिर्मुक्तः सुगतो हतदुर्नयः श्रीशः श्रीश्रितपादाब्जो वीतभीरभयङ्करः उत्सन्नदोषो निर्विघ्नो निश्चलो लोकवत्सलः लोकोत्तरो लोकपतिर्लोकचक्षुरपारधिः धीरधीर्बुद्धसन्मार्गः शुद्धसुन्दृतपूतवाक् प्रज्ञापारमितः प्राज्ञो यतिर्नियमितेन्द्रियः भदन्तो भद्रकृद्भद्रः कल्पप्रक्षो वरप्रदः समुन्मूलितकर्मारिः कर्म काष्ठाशु सूक्ष्मणिः कर्मण्यः कर्मठः प्रांशुर्हेयादेयविचक्षणः अनन्तशक्तिरच्छेत्यस्त्रिपुरारिस्त्रिलोचनः त्रिनेत्रस्त्र्यम्बकस्त्र्यक्षः केवलज्ञानवीक्षणः समन्तभद्रः शान्तारिर्धर्माचार्यो दयानिधिः सूक्ष्मदर्शी चितानङ्ग कृपालुर्धर्मदेशकः शुभं युः सुखसाद्भूतः पुण्यराशिरनामयः धर्मपालो जगत्पालो धर्मसाम्राज्यनायकः इति श्रीदिग्वासादि अष्टोत्तरशतनामधारी जिनेन्द्रेभ्यो नमो नमः धाम्नां पते तवामूनि नामान्यागमकोविदैः समुच्चितान्यनोध्यायन् पुमान् पूतस्मृतिर्भवेत् गोचरोऽपि गिरामासां त्वमवाग्गोचरो मतः स्तोता तथाप्यसन्दिग्धं त्वत्तोऽभीष्टफलं भजेत् त्वमतोऽसि जगद्बन्धुस्त्वमतोऽसि जगद्भिषक् त्वमतोऽसि जगद्धाता त्वमतोऽसि जगद्स्थितः त्वमेकं जगतां ज्योतिस् त्वन्द्विरूपोपयोगभाग् त्वन्त्रिरूप्यैकमुक्त्यङ्गः स्वोत्थानन्तचतुष्टयः त्वं पञ्चब्रह्मतत्त्वात्मा पञ्चकल्याणनायकः षड्भेदभावतत्त्वज्ञस्त्वं सप्तनयसङ्ग्रहः दिव्याष्टगुणमूर्तिस्त्वं नव केवललब्धिकः दशावतारनिर्धार्यो मां पाहि परमेश्वर युष्मन्नामावलीद्रब्ध विलसत्स्तोत्रमालया भवन्तं वरिवस्यामः प्रसीदानुग्रहाणनः इदं स्तोत्रमनुस्मृत्य पूतो भवति भाक्तिकः यः सम्पाठं पठत्येनं सस्यात् कल्याणभाजनम् ततः सदेदं पुण्यार्थी पुमान् पठतु पुण्यधीः पौरुहूतिं श्रियं प्राप्तुं परमामभिलाषुकः स्तुत्वेति मघवादेवं चराचरजगद्गुरुं ततस्तीर्थविहारस्य व्यथात् प्रस्तावनामिमां स्तुतिः पुण्यगुणोत्कीर्तिः स्तोता भव्यः प्रसन्नधिः निष्ठितार्थो भवान् स्तुत्यः फलं नैश्रेयसंसुखं यस्तुत्यो जगतान्त्रयस्य न पुनः
स्तोता स्वयं कस्यचित् धियो योगी जनस्य यश्च नितराम् ध्याता स्वयं कस्यचित् योनिन्द्रिं नयते नमस्कृतिमलम् नन्तव्यपक्षेक्षणः स श्रीमान् जगतान्त्रयस्य च गुरुर्देवः पुरुः पावनः तन्देवं त्रिदशाधिपार्चितपदं घातिक्षयानन्तरं प्रोत्थानन्तचतुष्टयञ्जिनमिमं भव्याब्जिनीनामिनं मानस्तम्भविलोकनानतजगन् मान्यन्ति लोकीपतिं प्राप्ता चिन्त्य बहिर्विभूतिमनघम् भक्त्या प्रवन्दामहे भक्त्या प्रवन्दामहे भक्त्या प्रवन्दामहे इति श्री भगवत्जन सहस्रनाम स्तोत्रम्।